ओं श्रीं ह्रीं क्लीं ग्लौं गं गणपतये नमः। वरवरद सर्वजनं मे वशमानय स्वाहा। ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः। शिवशक्त्यैकरूपिण्ये नमः। ओं नमः शिवाय। ओं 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 श्री गुरुभ्यो नमः। मुगलिचल्ल वेणुगोपाल दत्तात्रेय स्वामिने नमः। ओं शां मां जां ऐं ॐ श्रां दों त्रां घ्नं ॐ नमः शिवाय वेणुदत्तात्रेय नमः। ॐ ऐं द्रौ भ्रूं श्रीं वेणुदत्तलक्ष्मीदेव्यै नमः। ओं कमलाल श्रीमेरुचक्रमा नमः। ओं श्रीमात्रे नमः। ओं नमः शिवाय। ओं दत्तात्रेयाय विद्महे अत्रिपुत्राय धीमहि तन्नो दत्त प्रचोदयात्। ओं द्रौं दत्तात्रेयाय नमः। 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 ఈ దత్తాత్రేయ సహస్రనామ స్తోత్రం 1వ భాగం. మునయౌతు నిఖిలాగమ తత్వజ్ఞ బ్రహ్మజ్ఞానపరాయణ వదాస్మాకం ముక్త్యుపాయం సూత సర్వోపకారకం. నిఖిలాగమ తత్వజ్ఞ ब्रह्मज्ञानपरायण वदास्माकं मुक्त्युपायं सूत सर्वोपकारकं. सर्वदेवेषु को देवः सद्यो मोक्षप्रदो भवेत्. को मनुर्वा भवेत् तस्य सद्यः प्रीतिकरो ध्रुवं. सूत उवाच निगमागमतत्त्वज्ञो ह्यवधूतश्चिदम्बरः भक्तवात्सल्यप्रवणो दत्त एव हि केवलः. सदा प्रसन्नवदनो भक्तचिन्तैकतत्परः. तस्य नामान्यनन्तानि वर्तन्ते यथाप्यतः परम्. दत्तस्य नाम साहस्रं तस्य प्रीतिविवर्धनं. यच्चिदं पठते नित्यं दत्तात्रेयैकमानसः. मुच्यते सर्वपापेभ्यः स सद्यो नात्र संशयः. अन्ते तद्धाम संयाति पुनरावृत्तिदुर्लभम्. अस्य श्रीमद्दत्तात्रेय सहस्रनामस्तोत्रमन्त्रस्य अवधूत ऋषिः अनुष्टुप् दिगंबरो देवता. ओं बीजं ह्रीं शक्तिः क्रौं कीलकं श्रीदत्तात्रेय प्रीत्यर्थे जपे विनियोगः. अदध्यानं दिगंबरं पद्मविलेपितांगं बोधात्मकं मुग्धिकरं प्रसन्नं. निर्मानसं श्यामतनुं भजेऽहं दत्तात्रेयं ब्रह्मसमाधियुक्तम्. अधस्तोत्रं दत्तात्रेयो महायोगी योगेशश्चामरप्रभुः. मुनिर्दिगम्बरो बालो मायामुक्तो मदापहः. अवधूतो महानादः शङ्करो अमरवल्लभः. महादेवश्चादिदेवः पुराणप्रभुरेश्वरः. सत्त्वकृत्सत्त्वभद्भावः सत्त्वात्मा सत्त्वसागरः. सत्त्ववेत् सत्त्वसाक्षी च सत्त्वसाध्यो मरामराधिपः. भूतकृद्भूतभृच्छैव भूतात्मा भूतसम्भवः. भूतभावो भवो भूत वित्थदा भूतकारणः. भूतसाक्षी प्रभूतिश्च भूतानां परमागतिः. भूतसङ्गविहीनात्मा भूतात्मा भूतशङ्करः. भूतनादो महानाथ आदिनादो महेश्वरः. सर्वभूतनिवासात्मा भूतसन्तापनाशनः.
सर्वात्मा सर्वभृत् सर्वः सर्वज्ञ सर्वनिर्णयः सर्वसाक्षी बृहद्भानुः सर्ववित् सर्वमङ्गलः अन्तःसत्यः समपूर्णो एकाकी कमलापतिः रामो रामप्रियश्चैव विरामो रामकारणः शुद्धात्मा पावनोऽनन्तः प्रतीतः परमार्थभृत् हंससाक्षी विभुश्चैव प्रभुः प्रलयेत्यपि सिद्धात्मा परमात्मा च सिद्धानां परमागतिः सिद्धिसिद्धस्तदा साध्यः साधनो ह्युतमस्तदा युक्तमस्तदा सुलक्षण सुमेधावी विद्यावान् विगतान्तरः विजयविज्वरश्च महाबाहुर्बहूलानन्दवर्धनः अव्यक्तपुरुषप्राज्ञः परज्ञः परमार्थदृक् परापरविनिर्मुक्तो युक्तस्तत्त्वप्रकाशवान् दयावान् भगवान् भावी भावात्मा भावकारणः भवसन्तापनाशश्च पुष्पवान् पंडितो बुधः प्रत्यक्षवस्तुर्विश्वात्मा प्रत्यग्ब्रह्म सनातनः प्रमाणविगतश्चैव प्रत्याहारनियोजकः प्रणव प्रणवातीतः प्रमुखः प्रलयात्मकः मृत्युञ्जयो विविक्तात्मा शङ्करात्मा परो वपुः परमस्तनुविज्ञेयः परमात्मा परमात्मने संस्थितः प्रबोधकलनाधारः प्रभावप्रवरोत्तमः चिदम्बरश्चेद्विलासश्चिदाकाशश्चिदुत्तमः चित्तचैतन्यचित्तात्मा देवानां परमागतिः अचेत्यच्चेतनाधारश्चेतना चित्तविक्रमः चित्तात्मा चेतनारूपो लसत्पङ्कजलोचनः परं ब्रह्म परं ज्योति परं धाम परं तपः परं सूत्रं परं तत्रं परं तन्त्रं पवित्र परमोघवां क्षेत्रज्ञ क्षेत्रग क्षेत्राधारः पुरञ्जनः क्षेत्रसूर्यो लोकसाक्षी क्षेत्रवान् बहुनायकः योगेन्द्रो योगपूज्यश्च योग्यात्मविदां शुचिः योगमायाधरस्ताणुरचलः कलं कमलापतिः योगेशो योगनिर्माता योगज्ञानप्रकाशनः योगपालो लोकपाल संसारतमनाशनः गुह्यो गुह्यतमो गुप्तो विमुक्तो युक्तः सनातनः गहनो गगनाकारो गंभीरो गणनायक गोविंदो गोपतिर्गोप्ता गोभागो गोभाव संस्थितः गोसाक्षी गोतमारिश्च गांधारो गगनाकृतिः योगयुक्तो भोगयुक्तः शङ्कामुक्त समाधिमान् सहज सकलेशानः कार्तवीर्यवरप्रदः सरजो विरजो पुंसो पावनः पापनाशनः परावर विनिर्मुक्तः परं ज्योतिः पुरातनः नानाज्योतिरनेकात्मा स्वयं ज्योतिः सदाशिवः दिव्यज्योतिर्मयश्चैव सत्यविज्ञानभास्करः नित्यशुद्धः परः पूर्णः प्रकाशः प्रकटोद्भवः प्रमादविगतश्चैव परेशः परविक्रमः योगी योगो योगपश्च योगाभ्यासप्रकाशनः योक्ता मोक्ता विधाता च त्राता पाता निरायुधः नित्यमुक्तो नित्ययुक्तः सत्य पराक्रमः सत्यशुद्धिकरः सत्त्वस्तदा सत्त्वभृतां गतिः श्रीधर श्रीवपु श्रीमान् श्रीनिवासो अमरार्चितः श्रीनि श्रीपति श्रेष्ठ श्रेयस्कच्चरमाश्रयः त्यागी त्यागार्धसम्पन्ना त्यागात्मा त्यागविग्रहः त्यागलक्षणसिद्धात्मा त्यागज्ञ त्यागकारणः भोगो भोक्ता तदा भोग्यो भोगसाधनकारणः भोगी भोगार्थसम्पन्नो भोगज्ञानप्रकाशनः केवलकेशवकृष्णः कंवासाः कमलालयः कमलासनपूज्यश्च हरिरज्ञानकण्डनः महात्मा महदादिश्च महेशोत्तमवन्दितः मनोबुद्धिविहीनात्मा मानात्मा मानवाधिपः भुवनेशो बुद्भूतिश्च धृतिर्मेधा स्मृतिर्दया दुःखदावानलो बुद्धः प्रबुद्धः परमेश्वरः कामः क्रोधः चैव दम्भदर्पमो मदापहः अज्ञानतिमिरारिश्च भवारिर्भुवनेश्वरः रूपक्रोद्भोद्रूपभृद्रूपी रूपात्मा रूपकारणः रूपज्ञो रूपसाक्षी च नाम रूपो गुणान्तकः
अप्रमेय प्रमेयश्च प्रमाणं प्रणवाश्रय प्रमाणरहितो चिन्त्यश्चेतना विगतो अजरः अक्षरो अक्षरमुक्तश्च विज्वरोज्वरनाशनः विशिष्टो वित्तरय शास्त्री च दृष्टो दृष्टान्तवर्जितः गुणेशो गुणकायश्च गुणात्मा गुणभावनः अनन्तगुणसम्पन्नो गुणगर्भो गुणाधिपः गणेशो गुणनादश्च गुणात्मा गणभावनः गणबन्धुर्विवेकात्मा गुणयुक्तः पराक्रमी अतर्क्यः क्रतुरग्निश्च कृतज्ञसफलाश्रयः यज्ञश्च यज्ञफलदो यज्ञयुज्यो मरोत्तमः हिरण्यगर्भ श्रीगर्भ खगर्भः गुणपेश्वरः मायागर्भो लोकगर्भ स्वयंभोर्भुवनान्तकः निष्पापो निबिडो नन्दे बोधे बोधसमाश्रयः बोधात्मा बोधनात्मा च वेदवैतण्डकण्डनः स्वाभाव्यो भावनिर्मुक्तो व्यक्तो व्यक्तसमाश्रयः नित्यतृप्तो निराभासो निर्वाणः चरणश्रोः सुहृत् गुह्येशो गुणगम्भीरो गुणदोषनिवारणः गुणसङ्गविहीनश्च योगारेर्दर्पनाशनः आनन्दः परमानन्दः स्वानन्दसुखवर्धनः सच्चानन्दश्चिदानन्दः सर्वानन्दपरायणः तद्रूपसहजः सत्यः स्वानन्दसुमनोहरः सर्वान्तरश्चैव पूर्वात् पूर्वतरस्तथा खमयः खपरः खादिः खं ब्रह्म कतनुः खगः खवासा कविहीनश्च खनिधिः कपराश्रयः अनन्तश्चादिरूपश्च सूर्यमण्डलमज्जगः अमोघः परमामोघः परोक्षः परदः कविः विश्वचक्षुर्विश्वसाक्षी विश्वबाहुर्धनेश्वरः धनञ्जयो महातेजस्तेजिष्ठस्तैजसः सुखी ज्योतिर्ज्योतिर्मयो जेता ज्योतिषां ज्योतिरात्मकः ज्योतिषामपि ज्योतिश्च जनको जनमोहनः जितेन्द्रियो जितक्रोधो जितात्मा जितमानसः जितसङ्गो जितप्राणो जितसंसारवासनः निर्वासनो निरालम्बो निर्योगक्षेमवर्जितः निरीहो निरहङ्कारो निराशीर्निरुपाधिकः नित्यबोधो विविक्तात्मा विशुद्धोत्तमगौरवः विद्यार्थी परमार्थी च श्रद्धार्थी साधनात्मकः प्रत्याहारी निराहारी सर्वाहारपरायणः नित्यशुद्धो निराकाङ्क्षी पारायणपरायणः अणोरणुतरः सूक्ष्मः स्थूलतरस्तदा एकस्तदानेकरूपो विश्वरूपः सनातनः नैकरूपो विरूपात्मा नैकबोधमयस्तदा नैकनाममयश्चैव नैकविद्याविवर्धनः एकश्चैकान्तिकश्चैव नानाभावविवर्जितः एकाक्षरस्तदा बीजः पूर्णबिम्बः सनातनः मन्त्रवेद्यो मन्त्रवेदशास्त्रवेद्यो जगत्पतिः नानावीर्यधरश्चैव चक्रेशः पृथिवीपतिः प्राणेश प्राणदः प्राणः प्राणायामपरायणः प्राणपञ्चकनिर्मुक्तः क्रोशकोशपञ्चकवर्जितः निश्चलो निष्कलो संगो निष्प्रपंचो निरामयः निराधारो निराकारो निर्विकारो निरंजनः निष्प्रतीतो निराभासो निरासक्तो निराकुलः निष्ठा सर्वगतश्चैव निरारंभो निराश्रयः निरंतर सर्वगोप्ता शांतोदंतो महामुनिः निःशब्द सुकृत स्वस्थः सत्यवादी सुरेश्वरः ज्ञानदो ज्ञान विज्ञाने ज्ञानात्मानन्दपूरितः ज्ञानयज्ञविदां यदक्षो ज्ञानाग्निर्ज्वलनो बुधः दयावान् भवरोगारी चिकित्सा चरमागतिः चन्द्रमण्डलमध्यश्च चन्द्रकोटिसुशीतलः यन्त्रकृत्परमो यन्त्रे यन्त्रारूढः पराजितः यन्त्रवेद्यन्त्रवासश्च यन्त्राधारोदराधरः तत्त्वज्ञस्तत्त्वभूतात्मा महत्तमहत्तत्त्वप्रकाशनः तत्त्वसङ्ख्यानयोगज्ञः संख्यासाङ्ख्यशास्त्रप्रवर्तकः अनन्तविक्रमो देवो माधवश्च जनेश्वरः
साधु साधु वरिष्ठात्मा सावधानो मरोत्तमः निस्संकल्पो निराधारो दुर्धरो ह्यात्मविभूतिपतिः आरोग्य सुखदश्चैव प्रवरो वासवस्तदा परेशः परमोदारः प्रत्यक्चैतन्यदुर्गमः दुरादर्शो दुरावासो दूरत्वा परिणाशनः वेदविद्वेदकृद्वेदो वेदात्मा विमलाशयः विविक्तसेवी च संसारश्रवणाशनस्तदा ब्रह्मयोनिर्बृहद्योनिर्विश्वयोनिर्विदेहवान् विशालाक्षो विश्वनाथो आटकाङ्गदभूषणः अबाध्यो जगदाराध्यो जगदाढ्यवपालनः जनवान् धनवान् धर्मे धर्मगो धर्मवर्धनः अमृत शाश्वत साध्यः सुमनोहरः खलु ब्रह्म खलुस्तानो मुनीनां परमाङ्गतिः उपद्रष्टा तदा श्रेष्ठ शुचिभूतोषनामयः वेदसिद्धान्तवेद्यश्च मानसाह्लादवर्धनः देहाधन्यो गुणाधन्यो लोकाधन्यो विवेकवित् दुष्टस्वप्नवहरश्चैव गुरुर्गुरुवरोत्तमः कर्मे कर्म विनिर्मुक्तः संन्यासी साधकेश्वरः सर्वभावविहीनश्च तृष्णासङ्ग निवारकः त्यागी त्यागवपुस्त्यागस्त्यागदानविवर्जितः त्यागकारणत्यागात्मा सद्गुरुः सुखदायकः दक्षो दक्षादिवन्द्यश्च ज्ञानवादप्रवर्तकः शब्दब्रह्ममयात्मा च शब्दब्रह्मप्रकाशवान् ग्रसिष्णुप्रभविष्णुश्च स्वाहेष्णोर्विगतान्तरः वेद्वत्तमो महावन्द्यो विशालोत्तमवाङ्मुनिः ब्रह्मवेद्ब्रह्मभावश्च ब्रह्मर्षे ब्राह्मणप्रियः ब्रह्मप्रकाशात्मा ब्रह्मविद्याप्रकाशनः अत्रिवंशप्रभूतात्मा तापसोत्तमवन्दितः आत्मवासी विधेयात्मा क्षत्रिवंशविवर्धनः प्रवर्तनो निवृत्तात्मा प्रलयोदकसन्निभः नारायणो महागर्भो भार्गवप्रियकृत्तमः सङ्कल्पदुःखदलनः संसारतमनाशनः त्रिविक्रमश्रिधाकार त्रिमूर्तिश्रीगुणात्मकः भेदत्रयहरश्चैव आपत्रयनिवारकः दोषत्रयविभेदी च संशयार्णवखण्डनः असंशयस्वसम्मूढो ह्यवादी राजवन्दितः राजयोगे महायोगे स्वभावगलितस्तथा पुण्यश्लोकपवित्राङ्घ्रिर्ध्यानयोगपरायणः ध्यानस्थो ज्ञानगम्यश्च विधेयात्मा पुरातनः अविज्ञेयो यन्तरात्मा मुख्यबिम्ब सनातनः एव सञ्जीवनो जीव सिद्धिलासश्चिदाश्रयः महेन्द्रो अमरमान्यश्च योगेन्द्रो योगवित्तमः योगधर्मस्तदा योगस्तत्त्वस्तत्त्वविनिश्चयः नैकबाहुरनन्तात्मा नैकनामपराक्रमः नैकाक्षी नैकपादश्च नाथनाथोत्तमोत्तमः सहस्रशीर्षा पुरुषः सहस्राष्टसहस्रपात् सहस्ररूपदृक्चैव सहस्रारमयोद्धवः त्रिपादपुरुषश्चैव त्रिपादोर्ध्वसप्तदैव च त्र्यम्बकश्च महावीर्यो योगवीर्यविशारदः विजयी विनयी जेत वीतरागी विराजितः रुद्रो रौद्रो महाभीमः राज्ञमुख्यः सदा शुचिः अन्तर्ज्योतिरनन्तात्मा प्रत्यगात्मा निरन्तरः अरूपश्चात्मरूपश्च सर्वभोगविभावविनिर्वृतः अन्तःशून्यो बहिःशून्यशून्यात्मा शून्यभावनः अन्तःपूर्णो पूर्णो बहिःपूर्णः पूर्णात्मा पूर्णभावनः अन्तस्त्यागे बहिस्त्यागे त्यागात्मा सर्वयोगवान् अन्तर्योगे बहिर्योगे सर्वयोगपरायणः अन्तर्भोगे बहिर्भोगे सर्वभोगविदुत्तमः अन्तर्निष्ठो बहिर्निष्ठः सर्वनिष्ठामयस्तदा बाह्यान्तरविमुक्तश्च बाह्यान्तरविवर्जितः अन्तःशुद्धो विशुद्धश्च निर्वाणः प्रकृतेः परः अकालः कालनेवी च
कालकालो जनेश्वरः कालात्मा कालकर्ता च कालज्ञः कालनाशनः कैवल्यपददाता च कैवल्यसुखदायकः कैवल्यकलनाधारो निर्भरो हर्षवर्धनः हृदयस्थो ऋषिकेशो गोविंदो गर्भवर्जितः सकलागमपूज्यश्च निगमो निगमाश्रयः पराशक्ति पराकीर्तिः परावृत्तिर्निधि स्मृतिः परविद्या पराकांक्षेर्विभक्तेर्युक्ता सद्गतिः स्वप्रकाश प्रकाशात्मा स्वर परसंवेदनात्मकः संसेव्य स्वविदां स्वात्मा स्वासंवेद्यो नगच्छवि स्वानुसन्धानशीलात्मा स्वानुसन्धानगोचरः स्वानुसन्धानशून्यात्मा स्वानुसन्धानकाश्रयः स्वबोधदर्पणो भङ्गः कंदर्पकुलनाशनः ब्रह्मचारी ब्रह्मवेत्ता ब्राह्मणो ब्रह्मवित्तमः तत्त्वबोधसुधावर्ष पावन पापवा पावकः ब्रह्मसूत्र विधेयात्मा ब्रह्मसूत्रार्धनिर्दयः आत्यन्तिको महाकल्पः संकल्पावर्तनाशनः आदिव्याधिहरश्चैव संशयार्णवशोषकः तत्त्वात्मा ज्ञानसन्देशो महानुभवभावितः आत्मानुभवसम्पन्नः स्वानुभावसुखाश्रयः अचिन्त्यश्च मृहद्भानुः प्रमदोत्कर्षनाशनः अनिकेत प्रशान्तात्मा पुण्यावासो जगद्वपुः चिद्गतिश्चिन्मयश्चक्री मायाचक्रप्रवर्तकः सर्ववर्णविदारम्भी सर्वारम्भपरायणः पुराणप्रवरोदाता सुन्दरकनकाङ्गदी अनसूयात्मजो दत्तः सर्वज्ञः सर्वकामदः कामजित् कामपालश्च कामी कामप्रदागमः कामवान् कामघोषश्च सर्वकामनिवर्तकः सर्वकर्मफलोत्पत्तिः सर्वकामफलप्रदः सर्वकर्मफलैपूज्यः सर्वकर्मफलाश्रयः विश्वकर्मा कृतात्मा च कृतज्ञः सर्वसात्विकः सर्वारम्भपरित्यागी जडोन्मत्तपिशाचवान् भिक्षुर्भैक्षाकरश्चैव भैक्षाहारि निराश्रवी अकूलश्च अनुकूलश्च विकलो ह्यकलस्तदा जटिलो वनचारी च दण्डे मुण्डे च गण्डवान् देहधर्मविनिविहीनात्मा एकाकी सङ्गवर्जितः आश्रम्यनाश्रमारम्भो अनाचारी कराकर्मवर्जितः असन्देही च सन्देही न किञ्चिन्नः नृदेही देहशून्यश्च नाभावी भावनिर्गतः न ब्रह्मा च परब्रह्म स्वयमेव निराकुलः अनघश्च गुरुश्चैव नादनादोत्तमो गुरुः विभुज प्राकृतश्चैव जनकश्च पितामहः अनात्मा न च नानात्मा नीतिमतांबरः सहज सदृश सिद्धश्चैकश्चिन्मात्र एव च न कर्तापि च कर्ता च भोक्ता भोग विवर्जितः तुरीयस्तुरीयातीतः त्वच्च सर्वमयस्तदा सर्वाधिष्ठानरूपश्च सर्वज्ञेय विवर्जितः सर्वलोकनिवासात्मा सकलोत्तमवन्दितः देववृद्देह कृच्छैव देहात्मा देहभावनः देही देहविभक्तश्च देहभावप्रकाशनः लयस्थो लयविच्छैव लयाभावश्च बोधवान् लयातीतो लयस्यान्तो लयभावनिवारणः विमुखप्रमुखश्चैव प्रत्यग्मुखवदाचरी विश्वदृग्विश्वोत् विश्वक्षेमकरस्तदा अविक्षिप्तो अप्रमादी च अविक्षिप्तो प्रमादी च परमार्धदृक् स्वानुभावविहीनश्च अनुभावप्रकाशनः निरेन्द्रियश्च निर्बोध्य निराभासो निराकृतः निरहङ्काररूपात्मा निर्वपो सकलाश्रयः शोकदुःखहरश्चैव भोगमोक्षफलप्रदः सुप्रसन्नः सदा सूक्ष्मः शब्दस्ब्रह्मार्धसङ्ग्रहः आगमापायशून्यश्च स्थानदश्च सताङ्गतिः अकृतः सुकृतश्चैव कृतकर्मा विनिर्वृतः भेदत्रयहरश्चैव देहत्रयविनिर्गतः सर्वकाममयश्चैव सर्वकामविनिवर्तकः
सिद्धेश्वरो जरः पञ्चबाणदर्पहुताशरः चतुरक्षरबीजात्मा त्वभोश्चित्तिभूषणः अगाधबुद्धिरक्षुब्धश्चन्द्रसूर्याग्निलोचनः यमदंष्ट्रोतिहर्ता परमानन्दसागरः लीलाविश्वम्बरो भानुर्भैरवो भीमलोचनः ब्रह्मचर्माम्बरकालस्वच्छ स्वचलश्चलनान्तकः आदिदेवो जगद्योनिर्वासवारि विमर्दनः अविकर्म कर्म कर्मज्ञो अनन्यगमको गमः अबद्धकर्मशून्यश्च कामरागपुलश्चयः योगान्धकारमदनः पद्मजन्मादिवन्दितः भक्तकामोऽग्रजश्चक्री भावनिर्भावभावकः वेदान्तको महान्नग्रो नग्र्यो निगूहो निगोचरान्तकः कालाग्निशमनः शङ्खचक्रपद्मगदाधरः दीप्तो दीनपतिशास्ता स्वच्छन्दो मुक्तिदायकः व्योमधर्माम्बरो भेत्ता पद्मधारी धराधरः धर्मगुप्तो अन्वयात्मा च व्यतिरेकार्धनिर्णयः एकानेकगुणाभासा भासनिर्भासवर्जितः भावाभावस्वभावात्मा भावाभावविभाववित् योगिवृद्धहृदय विश्रामो अनन्तविद्याविवर्धनः विज्ञान्तश्रीकालज्ञस्तत्त्वात्मा ज्ञानसागरः इतीदं दत्तसाहस्रं सायं प्रातः पठेत्तु यः स इहामुत्र लभते निर्वाणं परमं सुखं गुरुवारे दत्तभक्तो भक्तिभावसमन्वितः पठे सदैव यो ह्येतत् स लभे चिङ्कितं ध्रुवम् इति श्रीमद्दत्तात्रेयपुराणे श्रीदत्तात्रेयसहस्रनामस्तोत्रं सम्पूर्णम्। ॐ द्रां दत्तात्रेयाय नमः। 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 श्री दत्तात्रेय सहस्रनाम स्तोत्रं రెండవ భాగం మధ్య కరిష్యే నమః। కదాచిత్ శంకరాచార్యశ్చింతయిత్వా దివాకరం किं साधितं मया लोके पूजया स्तुतिवन्दनैः बहुकाले गते तस्य दत्तात्रेयात्मको मुनिः स्वप्ने प्रदर्शयामास सूर्यरूपमनुत्तमम् उवाच शङ्करं तत्र पत्रद्रूपमधारयत् प्राप्यसे त्वं सर्वसिद्धिकारणं स्तोत्रमुत्तमम् उपदेक्ष्ये दत्तनामसहस्रं देवपूजितं दातुं वक्तुमशक्यं च रहस्यं मोक्षदायकं जपेषु पुण्यचेद्येषु चान्द्रायणसितेषु च यज्ञव्रतादिदानेषु सर्वपुण्यफलप्रदां शतवारं जपे नित्यं कर्मसिद्धिर्न संशयः एकेनोच्चारमात्रेण तत्स्वरूपं लभेन्नरः योगत्रयं च लभते सर्वयोगान्न संशयः मातृपितृगुरूणां च हत्यादोषो विनश्यति अनेन यः किमित्युक्त्वा रौरवं नरकं व्रजेत् पठितव्यं श्रावितव्यं श्रद्धाभक्तिसमन्वितैः संकरीकृतपापैश्च मलिनीकरणैरपि पापकोटिसहस्रैश्च मुच्यते नात्र संशयः तद्गृहे संस्थितं स्तोत्रं दत्तनामसहस्रकं सर्वावश्यादिकर्माणि समुच्चार्य जपे ध्रुवम् तत्तत्कार्यं च लभते मोक्षवान् योगवान् भवेत्। ओम अस्य श्री दत्तात्रेय सहस्रनाम स्तोत्र मंत्रस्य ब्रह्म ऋषि अनुष्टुप चंद्र श्री दत्तपुरुष परमात्मा देवता ओम हंस हंसाय विद्महे इति बीजं सोऽहं सोऽहं च धीमहि इति शक्तिः हंसः सोऽहं च प्रचोदयात् इति कीलकं श्री परमपुरुष परमहंस परमात्मा प्रीत्यर्थे जपे विनियोगः अदन्यासः। ओम हंसो गणेशाय अंगुष्ठाभ्यां नमः। ओम हंसी प्रजापतये तर्जनीभ्यां नमः।
हंसो महाविष्णवे मध्यमाभ्यां नमः ओम हंसैः संभवे नामिकाभ्यां नमः ओम हंसौ जीवात्मने कनिष्ठिकाभ्यां नमः ओम हंसः परमात्मने करतलकरपृष्ठाभ्यां नमः एवं हृदयादिषडङ्गन्यासः ओम हंसः सोऽहं हंसः इति दिग्बन्धः ध्यानं बालार्कप्रभमेन्द्रनीलजटिलं भस्माङ्गरागोज्ज्वलं शान्तं नादविलीनचित्तपवनं शार्दूलचर्माम्बरं ब्रह्माद्यैतनकादिभिः परिवृतं सिद्धैर्महायोगिभिः दत्तात्रेयमुपात्महे हृदि मुदा ध्येयं सदा योगिनाम् ओम श्रीमान् देवो विरूपाक्षो पुराणपुरुषोत्तमः ब्रह्मा परो यतीनाथो दीनबन्धुकृपानिधिः सारस्वतो मुनिर्मोक्षस्तेजस्वी भक्तवत्सलः धर्मो धर्ममयो धर्मे धर्मदो धर्मभावनः भाग्यदो भोगदो भोगे भाग्यवान् भानुरञ्जनः भास्करो वयः हट्भत्ता वावभोद्भवतारणः कृष्णो लक्ष्मीपतिर्देवः पारिजातापहारकः व्यकटाचलवासः शम्भोर्व्यकटाचलवासः कोल्लापुरजय श्रीजपवान् माघोरार्जितभिक्षुकः सेतुतीर्थविशुद्धात्मा रामध्यानपरायणः रामार्जितो रामगुरुर्रामात्मा रामदैवतः श्रीरामशिष्टो शिष्यो रामज्ञो रामैकाक्षर तत्परः श्रीराममन्त्र विख्यातो राममन्त्राब्धिपारगः रामभक्तो रामसखा रामवान् रामहर्षणः अनुसूयात्मजो देवदत्तश्चात्रेय नामकः रूपसुमतिप्राज्ञः श्रीधो वैकुण्ठवल्लभः विरजस्थानकश्रेष्ठ सर्वो नारायणप्रभुः कर्मज्ञ कर्मनिरतो निर्नृसिंहो वामनोच्युतः कविः काव्यो जगन्नाथो जगन्मोच्चरनामयः मत्स्यकूर्मो वराहश्च हरिकृष्णो महात्मयः रामो रामो वरघोपतिर्बोद्धः कल्के जनार्दनः गोविन्दो माधवो विष्णु श्रीधरो देवनायकः त्रिविक्रमकेशवश्च वासुदेवो महेश्वर संकर्षण पद्मनाभो दामोदर परशुचिः श्रीशैलवनचारी च भार्गवस्थानकोविदः गोबलनिवासी च स्वामी पुष्करिणी प्रियः कुम्भकोणनिवासी च काञ्चीवासी रसेश्वरः रसानुभोक्ता सिद्धेश सिद्धिवान् सिद्धवत्सलः सिद्धरूप सिद्धिविधिः सिद्धाचार प्रवर्तकः रसाहारो विषाहारो गन्धकादिप्रसेवकः योगी योगपरो राजा धृतिमान् मतिवान् शुचिः बुद्धिमान् नीतिमान् बालो मत्तो ज्ञानसागरः योगिस्तुतो योगिचन्द्रो योगिभञ्जो यतीश्वरः योगादिमान् योगरूपो योगीशो योगपूजित योगिपूजितः काष्ठयोगे दृढप्रज्ञो लम्बिका योगवान् दृढः केचरश्च कखपूष रश्मिवान् भूतभावनः ब्रह्मज्ञ सनकादिभ्यः रेपते कार्यसिद्धिमान् स्पृष्टा विहीनात्मा योगज्ञ योगमूर्तिवान् मोक्षश्रे मोक्षदो मोक्षे मोक्षरूपो विशेषवान् सुखप्रद सुखसौख्यः सुखरूप सुखात्मकः रात्रिरूपो दिवारूप संज्ञात्मा कालरूपकः कालकाल विवन्नश्च बालः प्रभुरतुल्यकः सहस्रजेष पुरुषो वेदात्मा वेदपारकः सहस्रचरणोऽनन्तः सहस्राष्टो जितेन्द्रियः स्थूलसूक्ष्मो निराकारो निर्महो मत्मत्तमोहवान् महीयान् परमाणुश्च जितक्रोधो भयापः योगानन्दप्रदाता च योगो योगविशारदः नित्यो नित्यात्मवान् योगे नित्यपूर्णो निरामयः दत्तात्रेयो देवदत्तो योगी परमभास्करः अवधूत सर्वनाथ सत्कर्ता पुरुषोत्तमः ज्ञानी लोकविमुक्तान्तः शीतोष्णा समबुद्धकः विद्वेषी जनसंहर्ता धर्मबुद्धिविचक्षणः नित्यतृप्तो विशोकश्च द्विभुजकामरूपकः कल्याणोऽभिजनो धीरो विशिष्टसुविचक्षणः श्रीमद्भागवतार्थज्ञो रामायण विशेषवान् अष्टादश पुराणज्ञो षड्दर्शन विजृम्भकः निर्विकल्प सुरश्रेष्ठो युक्तो युक्तमो लोकपूजितः
गुणातीत पूर्णगुणी ब्रह्मण्यो द्विजसंवृतः दिगंबरो महाज्ञेयो विश्वात्मात्मा परायणः वेदान्तश्रवणो वेदी कलावान् निष्कलत्रवान् मितभाषी औव्यो रामो जयशिवः सर्वज सर्वतो भद्रो जयकांक्षी सुखावहः प्रत्यद्यकेत्ति संहत्ता मन्दरार्चितपादुकः वैकुण्ठवासी देवेशो विरजा स्नानमानसः देवेरुनिलयो योगी बालार्कसमकान्तिमान् रक्ताङ्गः साकमलाङ्गश्च बहुवेशो बहुप्रियः महालक्ष्मी अन्नपूर्णेशः स्वधाकारो यतीश्वरः कर्णपोरोपः स्वर्णदायी मूलिकायन्त्रकोविदः अनीतमूलिकायन्त्रो भक्ताभीष्टप्रदो महान् शान्ताकारो महामायो माहुरस्थो जगन्मयः पद्मासनश्च सूक्ष्मांशी मिताहारो निरुद्यमः ध्यानात्मा ध्यानयोगात्मा ध्यानस्थो ध्यानसत्प्रियः सत्यध्यान सत्यमय सत्यरूपो निजाकृतिः त्रिलोकगुरुरेकात्मा भस्मोद्दोलितविग्रहः प्रिया प्रियसमपूर्णो लाभालाभसमप्रियः सुखदुःखसमोऽभिरीमान् हिताहितसमः परः गुरुब्रह्मा च विष्णुश्च महाविष्णुसनातनः सदाशिवो महेन्द्रश्च गोविन्दो मधुसूदनः कर्ताकारयिता रुद्रः सर्वचारी तु याचकः सम्पत्प्रदो वृक्षिरूपो मेघरूपस्तपः प्रियः तपोमूर्त्यस्तपोराशि तपस्वी च तपोधनः तपोमयस्तपः शुद्धो जनको विश्वसृग्विधिः तपस्सिद्धस्तपस्साध्य तपःकर्ता तपःक्रतुः तपस्यमस्तपः कीर्ति तपोदारस्तपोत्ययः तपोरेतस्तपोतस्तपो ज्योतिस्तपात्मा च त्रिनन्दनः निष्कल्मषो निष्कपटो निर्विघ्नो धर्मवेरुकः वैद्युतस्तारकः कर्म वैदिको ब्राह्मणो यतिः नक्षत्रतेजो दीप्तात्मा परिशुद्धो विमत्सरः जटे कृष्णाजनपदो व्याघ्रचर्मधरो वशी जितेन्द्रियश्चेरवासी शुक्लवस्त्राम्बरो हरिः चन्द्रानुजश्चन्द्रमुखः सुखयोगे वरप्रदः दिव्ययोगे पञ्चतपो मासत्तु वत्सराननः भूतज्ञो वर्तमानज्ञ हेयज्ञो धर्मवत्सलः प्रजाहितः सर्वहितो जनेन्द्रो लोकवन्दितः आकुञ्चयोगसम्बद्ध मलमूत्ररसादिकः कनकीभूतमलमलवाम् राजयोगविचक्षणः शकटादिविशेषज्ञो लम्बिकानीति तत्परः प्रपञ्चरूपे बलवान् एककोपेन वस्त्रकः दिगम्बरस्तोतरीयः सजटः सकमण्डलुः निर्दण्डश्चासिदण्डश्च देवेशपुरुषाकृतिः तुलसीकास्तमो माली च रौद्रस्फटिकमालिकः निर्मालिकशुद्धतरः ते च अमरवान् परः ऊर्ध्वपुण्डस्त्रिपुण्ड्राको द्वन्द्वहीन सुनिर्मलः निर्जटः सजटो हेयो पद्मशायी सुभोगवान् मोत्रस्पर्शो मलस्पर्शो जातिहीन सुजातिकः अव्यक्षभक्षो निर्भक्षो जगद्वन्दितदेहवान् पोषणो दोषणसमः कालाकालो दयानिधिः बालप्रियो बालरुचिर्बालवानति बालकः बालक्रीडो बालरतो बालसङ्गवृतो बलि बाललीला विनोदश्च कर्णाकर्षणभाकारकः क्रयानीतवणिक्पण्यो गुणसूपादिभक्षकः बालवद्गेतसन्दृष्टो मृष्टियुद्धकरश्चलः अदृश्यो दृश्यमानश्च द्वन्द्वयुद्धप्रवर्तकः पलायमानो बलाढ्यो बालः सत्सुसङ्गतः प्रत्यागतः पुनर्गच्छ चक्रवद्गमनागमनाकुलः सौरवृद्रोक्तः सर्वस्वो जनतार्थिकदेहवान् प्रहसन् प्रवदन् तत्तो दिव्यमङ्गलविग्रहः मायाबाला बालश्च मायावी पूर्णलीलो मुनीश्वरः बाहुरेशो विशुद्धात्मा यशस्वी कीर्तिमान् युवा
सविकल्प सच्चिदाभो गुणवान् सौम्यभावनः पिनाकी शशिमौली च वासुदेवो दिवस्पतिः सुशिरा सूर्यतेजश्च श्रीगम्भीरोष्टवोन्नतिः दशपद्मा त्रिशीर्षश्च त्रिभिर्व्याप्तो द्विशुक्लवान् त्रिसमश्च त्रितात्मश्च त्रिलोकश्च त्रयम्बकः चतुर्द्वन्द्वस्त्रियवना वनस्त्रिकामो हंसवाहनः चतुष्कलश्चतुर्दंश्रो गतिः शम्भुः प्रियाननः चतुर्मतिर्महादंश्रो वेदाङ्गी चतुराननः पंचशुद्धो महायोगी दशवानकः चतुर्मुखो नरतनूरजेयश्चाष्टवंशवान् चतुर्दश समद्वन्द्वो मुखुरङ्को दशांशवान् वृषाङ्को वृषभारूढश्चन्द्रतेजसुदर्शनः कामप्रियो महेशान चिदाकारो नरोत्तमः दयावान् करुणापूर्णो महेन्द्रो माहुरेश्वरः वीरासनसमासीनो रामो रामपरायणः इंद्रो वग्निर्यमः कालो निर्वृतेर्वरुणो यमः वायुश्च रुद्रश्चेशानो लोकपालो महायशः यक्षगन्धर्वनागाश्च किन्नरशुद्धरूपकः विद्याधरश्चाधिपति चारणः पन्नगेश्वरः चण्डिकेश प्रचण्डश्च घण्टानादरतः प्रियः वीणाध्वनिर्वैनतेजो नारदस्तुम्बरुर्हरः वीणा प्रचण्ड सौन्दर्यो राजीवाक्षश्च मन्मदः चन्द्रो दिवाकरो गोपः केसरी सोमसोदरः सनकसुखयोगी च नन्दीषण्मुखरागकः गणेशो विघ्नराजश्च चन्द्राभो विजयो जयः अतीतकालचक्रश्च तामसकालदण्डवान् विष्णुचक्रः त्रिशूलेन्द्रो ब्रह्मदण्डो विरुद्धकः ब्रह्मास्त्ररूपो सत्येन्द्रः दैत्यमान् गोपतिर्भवः वसिष्ठो वामदेवश्च जाबाली कण्वरूपकः संवर्तरूपो मौद्गल्यो मार्कण्डेयश्च काश्यपः त्रिजटो गार्घ्यरूपी च ऋषनाथो महोदयः तस्तादिशाकरः कर्मकाश्यपश्च त्रिरूपवान् जमदग्नेश्वर सर्वरूपः सर्वनाथो यतीश्वरः अश्वरूपी वैद्यपतिर्गरकण्ठोऽम्बिकार्चितः चिन्तामणिः कल्पवृक्षो रत्नाद्रिरोधति प्रिय रत्नाधिरोधति प्रिय महामण्डोकरूपे च कालाग्नि समविग्रहाधारशक्तिरूपे च कौर्म पञ्चाग्निरूपकः क्षीरार्णवो महारूपो वराहश्च धृतावनिः ऐरावतो जनः पद्मो वामनः कुमुदात्मवान् पुण्डरीक पुष्पदन्तो मेघश्चन्नो भ्रचारकः स्थितोत्पलाभो द्युतिमान् दृढो रस्कः सुरार्चितः पद्मनाभसुनाभश्च दशशेषस्यतोदरः अवाङ्मुखो पञ्चवक्त्रो रक्षाख्यात्माद्विरूपकः पन्नमण्डलसञ्चारी वेदिष्टः सर्वपूजितः सुप्रसन्नात्मा स्वभक्ताभिमुखो मृदुः आवाहित सन्निहितो वरदो ज्ञानवश्रितः शालिग्रामात्मको ध्यातो रत्नसिंहासनस्थितः अर्घ्यप्रियः पाद्यतुस्तश्चाचं याचितपादुकः पंचामृतस्नानविधि शुद्धोदकः सुसञ्चितः गन्धाक्षतसु सम्प्रीतः पुष्पालङ्कारभूषणः अङ्गपूजा प्रियः सर्वो महाकीर्तिर्महाभुजः नामपूजा विशेषज्ञः सर्वनामस्वरूपकः रूपितो दिव्यरूपात्मा दीपितो बहुदीपवान् बहुनैवेद्यसंवृष्टो निराजनविराजितः सर्वातिरञ्जितानन्द सौख्यवान् धवलार्जुनः विरागो निर्विरागश्च यज्ञार्चाङ्गो विभूतिकः उन्मत्तो भ्रान्तचित्तश्च शुभचित्तः शुभाहुतिः सुरैरिष्टो लगिष्टिश्च बहिष्टो बहुदायकः महिष्ठ सुमहोजाश्च अलिष्ट सुप्रतिष्ठितः काशीगङ्गाम्बुमध्यश्च
कुलश्रीमन्त्रजापकः त्रिपुरान्वितबालश्च सर्वाङ्गलिप्तभूतिकः अनादिनिधनो ज्योते भार्गवाद्या सनातनः तापत्रयोपशमनो मानवासो महोदयः येष श्रेष्ठो महारौद्रकालमूर्ते सुनिश्चयः ऊर्ध्वसमूर्धलिङ्गश्च हिरण्यो हेमलिङ्गवान् सुवर्णस्वर्णलिङ्गश्च दिव्यमूर्तिर्दिवस्पतिः दिव्यलिङ्गो भवो भव्यः सर्वलिङ्गस्तु सर्वकः शिवलिङ्गः शिवो मायो ज्वलस्तु ज्वललिङ्गवान् आत्मा चैवात्मलिङ्गश्च परमो लिङ्गपरापालिङ्गपारगः सोमसूर्यस्वर्वलिङ्गः पाणियन्त्रपवित्रवान् सद्यो जातस्तपोरूपो भवोद्भव अनीश्वरः तत्सवेद्रोपसविता वरेण्यश्च प्रचोदयात् दूरदृष्टिर्दूरगतो दूरश्रवणतर्पितः योगपीठस्थितो विद्वान् नमस्कारितरासवः नमस्कृत सुनश्चापि वज्रकश्चातिभीषणः ज्वलन्मुख प्रतीवाणी सकड्गो द्राविडप्रजः पशुघ्नश्च रसोन्मत्तो रसोद्वमुखरञ्जितः रसप्रियो रसात्मा च रसरूपी रसेश्वरः रसादिदैवतो भौमो रसाङ्गो रसभावनः रसोन्मदो रसकरो रसेन्द्रो रसपूजकः रससिद्धरसो रसद्रव्यो रसोन्मुखः रसाङ्गितो रसापूर्णो रसदो रसिको रसि गन्धकादस्तालकादो गौरस्फटिकसेवनः कार्यसिद्धकार्यरुचिर्बहुकार्यो न कार्यवान् अभेदी जनकर्ता च शङ्खचक्रगदाधरः कृष्णाजनकिरीटी च श्रीकृष्णाजनकन्तुकः मृगयायी मृगेन्द्रश्च गजरूपी गजेश्वरः दृढव्रत सत्यवाजी कृतज्ञो बलवान् बलः गुणवान् कार्यवान् दान्तः कृतशोभो दुरासदः सुकालो भूतनिहितः संवर्धश्चाण्डनायकः सम्पूर्णदृष्टिरक्षुब्धो जनैकप्रियदर्शनः नीतात्मा पद्मधरो ब्रह्मवांश्चानसूयकः उञ्चवृत्तिरनीशश्च राजभोगी सुमालिकः कुमारो जराहीरो चारग्नो मन्दुलेक्षणः सुपादस्वङ्गुलीकश्च सुजङ्गः सुभजानुकः सुबोरुः शुभलिङ्गश्च सुनाभो जगनोत्तमः सुपार्श्वसुस्तनो नीलः सुवक्त्रश्च सुजत्रुकः नीलग्रीवो महास्कन्दः सुभुजो दिव्यजङ्गकः सुहस्तरेको लक्ष्मीवान् दीर्घपृष्ठो यतिश्चलः उन्मीलितोन्मीलितश्च विशालाक्षश्च शुभ्रकः शुभमध्यः सुबालश्च सुशिरानीलरोमकः बिम्बोष्ठः शुभ्रदन्तश्च विद्युजह्वः सुतामुखः दीर्घनाथः सुताम्रस्थः सुकपलो सुकपोलः सुकर्णकः विशिष्टग्रामणिस्कन्दः शिखिवर्णो विभावसुः कैलासेशो विचित्रज्ञो वैकुण्ठेन्द्रो विचित्रवान् मनसेन्द्रश्चक्रवालो महेन्द्रो मन्दारधिपः मलयो विन्ध्यरूपश्च हिमवान् मेरुरूपकः कुबेशो नव्यरूपात्मा मैनाको गन्धमादनः सिंहासलश्च वेदाद्रिः श्रीशैलः क्रकचात्मकः नानाचलश्चित्रकूटो दुर्वासो पर्वतात्मजः यमुना कृष्णवेणीशो भद्रेशो गौतमीपतिः गोदावरीशो गङ्गात्मा शोणकौ कौशिकीपतिः नर्मदेशस्तु कावेरी ताम्रपर्णीश्वरो जटि सरिद्रूपानदात्मा च समुद्रः सरिरीश्वरः कादिनीशः पावनीशो नलिनीशः सुचक्षुमान् सीता नदीपतिः सिन्धूरी वेशी मुरलीपतिः लवणेक्षुक्षीरनिधिः सुराब्धिः सर्पिरम्बुधिः दयाब्धिशुद्धजलधि तत्त्वरूपी धनाधिपः भूपालमधुरागज्ञो मालनीरागकोविदः पौण्ड्रक्रियाज्ञ श्रीरागो नानारागार्णवन्तकः वेदादिरूपो ह्रीं रूपो ह्रूं रूप क्लीं विकारकः ग्लूमय क्लीमय प्रख्यो ॐमयः क्रौमयो भटः धेमयो लुङ्मयो लाङ्गो
ఖమ్మయ ఖం ఖమ్మయ ఖగః ఖమ్మయో ఞమయో మయశ్చాంగో బీజాంగో బీజజమ్మయః ఝంకర జంకరస్థంకరస్థంగో లంకరో ఢంకరోలుకః తంకరస్థంకరతుంగో ద్రాముద్రారూపకః సుతః దక్షోదండీ దానవగ్నో అప్రతిద్వంద్వవామదః లం రూపో నం స్వరూపశ్చ పంకజాక్షశ్చ భమ్మయః మహేంద్రో మధువోక్తా చ మందరేతాస్తు భమ్మయః రమ్మయో రింకరో రంగో లంకరః వమ్మయః సంసరః శంకర షణ్ముఖో హంసః శంకర శంకరోక్షయః ఓమిత్యేకాక్షరాత్మా చ సర్వబీజస్వరూపకః శ్రీకర శ్రీప్రదః శ్రీశः శ్రీనిధి శ్రీనికేతనः పురుషోత్తమ సుఖీ యోగి దత్తాత్రేయో హృది ప్రియః తత్సంయుత సదా యోగి ధీరతంత్ర సుసాధకః పురుషోత్తమో యతి శ్రేష్టో దత్తాత్రేయ సఖీత్వవాన్ వసిష్ఠవామదేవాభ్యాం దత్తః పురుష ఈరితః యావత్ తిష్టేతే యస్మిన్ తావత్ తిష్టతి తత్సుఖః యైదం శృణుయాన్నిత్యం బ్రహ్మ సాయుజ్యతాం వ్రజేత్ భుక్తిముక్తికరం తస్య నాత్ర కార్యా విచారణ ఆయుష్మంతు ఆయుష్మత్పుత్రపౌత్రాంశ్చ దత్తాత్రేయ ప్రదర్శయేత్ ధన్యం యశస్యమాయుష్యం పుత్రభాగ్య వివర్ధనం కరోతి లేఖనాదేవ పరార్థం వా న సంశయః యః కరోత్యుపదేశం చ నామదత్త సహస్రకం సచయాతి చ సాయుజ్యం శ్రీమాన్ న సంశయః పఠనాత్ శ్రవణాద్వాపి సర్వాన్ కామానవాప్నుయాత్ ఖేచరత్వం కార్యసిద్ధిం యోగసిద్ధిమవాప్నుయాత్ బ్రహ్మరాక్షసవేతాళై పిశాచైకామినీముఖైః పీడాకరై సుఖకరై గ్రహైర్దుష్టైర్న బాధ్యతే దేవై పిశాచైర్ముచ్యేత సకృదుచ్చారణేన తు అస్మిన్ దేశే స్థితం చైతస్ పుస్తకం దత్తనామకం పంచయోజన విస్తారం లక్షణం నాత్ర సంశయః సర్వబీజ సమాయుక్తం స్తోత్రం నామ సహస్రకం సర్వమంత్రస్వరూపం చ దత్తాత్రేయ స్వరూపకం ఏకవారం పఠిత్వా తు తామ్రపాత్రే జలం పృషేత్ పీత్వా చేత్ సర్వరోగైశ్చ ముచ్యతే నాత్ర సంశయః శ్రీవశ్యం పురుషవశ్యం రాజవశ్యం జయావహం సంపత్ప్రదం మోక్షకరం పఠే నిత్యమతంద్రితః లీయంతేస్మిన్ ప్రపంచాద్దాన్ వైరికుశోకాదికారితః పఠనాత్తు ప్రసన్నోహం శంకరాచార్య బుద్ధిమాన్ భవిష్యతి న సందేహః పఠిత ప్రాతరేవ మాం ఉపదేక్ష్యే సర్వయోగాన్ లంబికాది బహూన్ వరాన్ దత్తాత్రేయస్సు చేత్యుక్త్వా స్వప్నే చాంతరధీయత స్వప్నాదుత్థాయ చాచార్యః విస్మయం పరమం గతః స్వప్నోదేదిష్టం తం స్తోత్రం దత్తాత్రేయేన యోగినా సహస్రనామకం దివ్యం పఠిత్వా యోగవాన్ భవేత్ జ్ఞానయోగయతిత్వం చ పరాకాయ ప్రవేశనం బహువిద్యాకేచరత్వం దీర్ఘాయుస్తత్ప్రసాదతః తదారభ్య భువి శ్రేష్టః ప్రసిద్ధశ్చాభవద్యతి इति श्री शंकराचार्य स्वप्नावस्थायां दत्तात्रेयोपदेशितं सकल पुराण वेदोक्त प्रपंचार्ध सारवस्तोत्रं संपूर्णम्। ओम द्राम दत्तात्रेयाय नमः। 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 दत्तात्रेयाय विद्महे अत्रिपुत्राय धीमहि तन्नो दत्त प्रचोदयात्। लोका समस्ता सुखिनो भवन्तु। लोका समस्ता सुखिनो भवन्तु। लोका समस्ता सुखिनो भवन्तु। ओम शांति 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 स्वस्ति।